संस्कृत सप्ताहोत्सवम् अमृतोत्सवञ्च अभिलक्ष्य प्रवर्तमाने अस्मिन् व्याख्यानसत्रे संरक्षकाः केन्द्रीय संस्कृत विश्वविद्यालयस्य कुलपतयः पूज्याः वेदान्तादिशास्त्रपारगाः बहूनां परिसराणां निर्मातारः प्रोफेसर के.बी. सुब्बारायुडु महोदयाः अधिसभम् अंतर्जाल माध्यमेन संबद्धाः अस्माकं शाब्दिक शिरोमणयः काशीस्थाः इदानीं श्री सोमनाथ संस्कृत विश्वविद्यालयस्य कुलपतिपदं विभूषयन्तः अस्य सत्रस्य मुख्यातिथयः पूज्याः गुरुकल्पाः प्रोफेसर गोपबंधु मिश्रवर्याः अस्माकं समेषां शास्त्रज्ञानां पूजास्थानानि महात्मानः सर्वदा सत्यवादिनः महान्तः वैयाकरणाः दिव्याः गंगानाथ झा परिसरस्य परिसर प्रमुखाः निदेशकाः प्रोफेसर ललित कुमार त्रिपाठी वर्याः भवतां समेषां श्रीचरण कमलेषु अस्माकम् अनन्ताः प्रणामाः। सहैव अन्तर्जाल माध्यमेन संबद्धाः सन्ति परिसरस्य आचार्याः प्रोफेसर जनार्दन मणि पांडे प्रभृतयः अन्ये श्रोतारः छात्राश्च। सौभाग्यम् अस्माकं यदहम् इदानीं व्याकरणस्य वैशिष्ट्यं महत्त्वं च वक्तुं भवद्भिः आहूतः। यद्यपि अयं कालः व्यस्ततायाः कालः प्रचलति, सौभाग्यम् अस्माकम् आविश्वम् इदानीं संस्कृतस्य उत्सवः प्रचलन् विद्यते। सर्वत्रैव किञ्चित् व्याख्यानं वेदादिपरायणं प्रचलद् दृश्यते इति महत् प्रमोदस्थानम्। अस्मिन् अवसरे मयापि व्याकरणस्य वैशिष्ट्यं महत्त्वं च इति विषयम् अधिकृत्य किञ्चित् वक्तव्यमस्ति। भवद्भिः सर्वैः विदितमेव यत् सर्वेषां ज्ञानानां मूलं तावत् अस्माकं वेदः। वेदम् अधिकृत्यैव सर्वेऽपि वादाः सर्वाणि अपि शास्त्राणि सर्वाः विद्याः लोके प्रथिताः सन्ति। उक्तञ्च हरिणा तस्य अर्थवाद रूपाणि निश्चित्य स्वविकल्पजा एकत्वीनां द्वैतीनां प्रवादा बहुधा मता। तर्हि सर्वस्यापि ज्ञानस्य सर्वस्यापि धर्मस्य सर्वस्यापि ज्ञानस्य मूलं तावदस्माकं वेदः। किन्तु वेदस्य अर्थबोधः वेदस्य अध्ययनं वेदार्थज्ञानं कथं भवेत् एतदर्थं तदङ्गानि प्रवर्तन्ते। ज्ञातचरमेव तत्र भवतां समेषां वेदस्य षडङ्गानि अधीत्य एव अस्माभिः वेदार्थः अवगन्तुं शक्यते। वेदार्थज्ञानस्य किं प्रयोजनम् इति वक्तव्यं नास्ति, तत्र भवतां ज्ञातचरमेव। पुरुषस्य ये चत्वारः अर्थाः ते सर्वेऽपि अर्थाः वेदार्थज्ञानाधीना। तत्रापि यस्तावत् परमः पुरुषार्थः मोक्षः स तु वेदार्थ ज्ञानेनैव जायते इति विदितचरमेव। तर्हि तस्य यानि खलु षडङ्गानि तेषु षट्सु अङ्गेषु एकम् अङ्गं व्याकरणमपि अस्ति। व्याकरणं तावत् मुखस्थानीयम् अङ्गम्।
वेदस्य मुखमुच्यते यतो हि तेषु सर्वेषु अंगेषु इदम अंगम प्राधान्यं भजते। इदम अंगम न केवलं वेदस्य उपकारकम् अपितु अन्यानि यानि अंगानि तेषामपि अंगानाम् इदम उपकारकम् या खलु अस्माकं चतुर्दश विद्याः अष्टादश विद्या वा शास्त्रे प्रोक्ताः सन्ति तासां सर्वासामपि विद्यानाम् इदमेव व्याकरणम् उपकारकम्। इदं व्याकरणं विना अन्येन प्रकारेण अन्यानि अंगानि अस्माभिः पठितुं न शक्यन्ते। अतएव एकत्र हरिः वदति तद्वारम् अपवर्गस्य वाङ्मलानां चिकित्सितं पवित्रं सर्वविद्यानाम् अधिविद्यं प्रकाशते। तर्हि अस्य पद्यस्य अन्ये हि अंशाः सन्ति तत्र वयं न गच्छामः, किन्तु अधिविद्यं प्रकाशते अर्थात यावत्यः लोके विद्याः प्रसिद्धाः तासु सर्वासु विद्यासु इदं व्याकरणं प्रकाशते। अर्थात तस्य अयम् अभिप्रायः तत्र तत्र टीकाकृद्भिः प्रोक्तः वर्तते। सर्वासां विद्यानां शरीरं तावत् शब्दात्मकं वाक्यात्मकं शब्दस्य वाक्यस्य भाषायाः शुद्धिः संस्कारः व्याकरणेन भवति। अतः सर्वासु विद्यासु इयं व्याकरण विद्या अनुस्यूता वर्तते, सर्वत्र संबद्धा वर्तते। अतः इमां व्याकरण विद्याम् अनादृत्य कोऽपि अन्यत् शास्त्रं पठति तत् शास्त्रं पठितुम् अवगन्तुं कश्चनपि जनः समर्थः भवितुं नार्हति। अतएव क्वचित् क्वचित् उच्यते, उक्तमपि वर्तते, काणादं पाणिनीयञ्च सर्वशास्त्रोपकारकम्। अर्थात तर्कशास्त्रं पाणिनीयं नामत्र न केवलं पाणिनीयं व्याकरणम् उपलक्षणम् इदं व्याकरण सामान्यस्य। अर्थात तर्कशास्त्रं विना व्याकरण शास्त्रं विना किमपि शास्त्रं पठितुम् अशक्यम्। एतावता सर्वेषां शास्त्राणाम् उपकारकम् इदं व्याकरणं वर्तते। किन्तु अत्र प्रश्नः भवति, लोके बहव्यः भाषाः सन्ति, अंग्रेजी प्रभृतयः, हिंदी भाषा, अंग्रेजी भाषा, बंगाली भाषा, रूसी भाषाः, विविधाः भाषाः लोके प्रसिद्ध्यन्ति। तासां सर्वासां भाषाणां किंचित् किंचित् व्याकरणं वर्तते एव, किन्तु ते व्याकरणानां वैशिष्ट्यं तथा नास्ति यथा अस्माकं संस्कृत व्याकरणस्य वैशिष्ट्यम्। कुतः? अन्यासु भाषासु प्रवर्तमानं पठ्यमानं यद् व्याकरणम् अस्माभिः दृश्यते तस्य व्याकरणस्य एकमेव प्रयोजनं, तच्च प्रयोजनं भाषायाः शुद्धिः, वाक्यानां संरचना, पदानां प्रयोगः सम्यक् कथं भवेत् अत्रैव तानि व्याकरणानि यतन्ते। किन्तु मदीयं यत् संस्कृत व्याकरणं तस्य व्याकरणस्य तत् प्रयोजनं तावत् गौणं भवति। भवन्तः वदन्ति कथं भाषायाः शुद्धिः, भाषायाः सम्यक् प्रयोगः संस्कृत व्याकरणस्य वैशिष्ट्यं नास्ति किम्? अस्ति, यद्यपि अस्ति, किन्तु तस्य मुख्यता भाष्यकृता नैव प्रदत्ता। एकं वाक्यम् अहं संस्मरामि। पस्पसाहनिके एकत्र वदति भाष्यकारः, प्रयोगे धर्मश्चेत् तदा सर्वोऽपि लोकः अभ्युदयेन युज्येत। एवं कश्चन प्रश्नः स्थापितः। अमुं प्रश्नम् अग्रे संस्थाप्य स वदति, भो कः मत्सरः? यदि सर्वस्य लोकस्य यदि अभ्युदयः भवति, कल्याणं भवति, तर्हि मात्सर्यं कथं? तदा वदति, नैव कश्चन मत्सरः।
व्यतिरेकोऽपि दृश्यते तत्रत्या पंक्तिः अन्यथा भवितुम् अर्हति किन्तु अभिप्रायः अयमेव। भाष्यकारः तत्र वदति लोके एवं दृश्यते शास्त्रे कृत प्रयत्नाः अप्रवीणाः अकृत प्रयत्नाश्च प्रवीणाः। अर्थात शास्त्रे व्याकरण शास्त्रे बहुश्रमः केनापि कृतः वर्तते अथापि सः भाषां वक्तुं सम्यक् भाषां वक्तुं कदाचित् क्वचित् असमर्थः भवति किन्तु शास्त्रम् अनधीत्यापि कश्चन अभ्यास बलेन व्यवहार बलेन सम्यक् संस्कृतं ब्रूते इति अस्माभिः दृष्टं वर्तते। एतावता व्याकरण पठनस्य सम्यक् संस्कृत भाषणम् इति प्रयोजनम् अस्माभिः वक्तुं न शक्यते। अयं तत्र प्रसंगः आगतः। न केवलम् एकः एव प्रसंगः अपि तत्रैव अन्योपि प्रसंगः वर्तते। लोक व्यवहारः सम्यक् प्रचलेत् भावाविष्करणं सम्यक् भवेत् एतदर्थं भाषा अपेक्षिता भवति भाषायाः आवश्यकता भवति किन्तु सा भाषा शुद्धा एव भवेत् इति कश्चन लोके आग्रहः नास्ति। भवान् वदति कथमेवं? भगवान् भाष्यकारः स्वयमेव तत्र वदति एकत्र याज्ञे कर्मणि नानृतं वदेत् यरवाणस्तरवाणोनां ऋषयो बभूवुः यद्वा नः तद्वा नः इति वक्तव्ये अन्यथा तैः ताभ्यां ऋषिभ्यां प्रोक्तम् अथापि तौ ऋषि पाप भाजौ न भवतः। एतावता लोक भाषायां व्याकरणस्य प्राधान्यं नास्ति। अत्र विषयद्वयम् इदानीम् आगतम्। भाषायाः शुद्धिः व्याकरणेन भवति इति न। शुद्धा भाषा अभ्यास बलेनापि वक्तुं शक्यते। अतएव यदा शक्तिग्रहस्य उपायाः प्रोक्ताः तत्र सर्वादौ सर्वप्रमुखः लोक व्यवहारः एव प्रदत्तः। अतएव शक्तिग्राहक शिरोमणिः लोक व्यवहारः इति सर्वैः प्रोच्यते। किंच लोक भाषायां यदि शुद्धं संस्कृतं नोच्यते तावतापि काचित् क्षतिर्नास्ति इति भाष्यात् प्रतीयते। तर्हि भाषायाः का आवश्यकता व्याकरणस्य का आवश्यकता इति प्रश्नः इदानीम् आगच्छति। तर्हि भो अन्यासु भाषासु लिखितं पठ्यमानं यद् व्याकरणं वर्तते तादृशम् अस्माकं व्याकरणं नास्ति। संस्कृतस्य यद् व्याकरणं वर्तते तद् व्याकरणं न केवलं भाषायाः शुद्धये अपितु अस्य व्याकरणस्य यथा अन्येषां शास्त्राणां यद्यत् प्रयोजनं भवितुमर्हति तदपेक्षया अधिकं प्रयोजनम् अस्य व्याकरणस्य वर्तते। पश्यतु यद्यपि मन्येऽहं पूर्वं लोकदृष्ट्या वयं पश्यामः मोक्षः इत्यादिकं तु अनन्तरं चर्चा क्रियते। अहं सर्वदा इदम् इच्छामि लोकदृष्ट्या किं वैशिष्ट्यं किं महत्त्वं। भाष्यकृता यावन्ति अन्यानि वैशिष्ट्यानि प्रयोजनानि महाभाष्ये वाक्यपदीये भर्तृहरिणा वा प्रतिपादितानि तानि सर्वाणि अस्माभिः ज्ञायन्ते एव। तद्रीत्या तत्पद्धत्या तानि प्रयोजनानि पठ्यन्ते एव। किन्तु अहम् एकत्र गच्छामि। एकं प्रयोजनं यद्यपि गौण प्रयोजनेषु परिगणितं लिखितम् असंदेहार्थं चाध्येयं व्याकरणम्। इदं प्रयोजनं सर्वथा लौकिकं प्रयोजनं भवितुमर्हति। यद्यपि इदमपि प्रयोजनं भगवता भाष्यकृता वेद दृष्ट्या एव प्रतिपादितं किन्तु तत्र वेदे अस्य प्रयोजनं तु अस्त्येव अन्यथा कर्तुं न शक्यते। यतो हि उदात्तादि स्वर भेदेन समास भेदः
अर्थभेदः, अर्थभेदेन अनुष्ठानभेदः, अनुष्ठानभेदेन फलभेदः भवत्येव। श्रुतमपि अस्माभिः दुष्टः शब्दः स्वरतो वर्णतो वा मिथ्या प्रयुक्तो नतमर्थमाः सवाग वज्रो यजमानं हिनस्ति यथेन्द्र शत्रुः स्वरतो पराधात् इत्यादि वचनैः तत्र व्याकरणं विना कीदृशः फलभेदः भवति इति अस्माभिः श्रुतं। किन्तु लोकदृष्ट्या अस्य महत् प्रयोजनं वर्तते। भाषायाः शुद्धिः, शुद्धा भाषा यदि कश्चन संस्कृत भारत्यां 15 दिवसात्मकः 15 दिवसेषु कश्चन संस्कृतस्य प्रशिक्षणं प्राप्नोति, नूनमेव सः संस्कृतं वक्तुमर्हति, सन्देहः नास्ति। इदानीं दिनद्वयात् प्राक् काशी हिंदू विश्वविद्यालयस्य IIT मध्ये एकः आचार्यः अस्ति, प्रोफेसर रामनाथन महोदय। तस्य वाक्यानि अस्माभिः श्रुतानि, तस्य भाषापि श्रुता, भाषाशैली श्रुता, व्याकरण प्रयोगः दृष्टः। मन्येऽहं तादृशं व्याकरणं तेन नाधीतं स्यात्, किन्तु अभ्यासेन तस्य संस्कृतं बहु सम्यक् अस्माभिः दृष्टम्। अन्यत्रापि बहुषु स्थलेषु एवम् अस्माभिः दृष्टाः सन्ति। किन्तु यदा भाषायां कश्चन सन्देहः भवति, तस्य सन्देहस्य अपाकरणम् अन्येन किञ्चित् उपायेन अस्माभिः लोकेऽपि कर्तुं न शक्यते। अतः लोकभाषायामपि सन्देह निवृत्तिः, इदं वाक्यं शुद्धम् अशुद्धं वा एतदस्माभिः व्याकरणेनैव कर्तुं शक्यते, अन्येन किञ्चित् उपायेन कर्तुमेव न शक्यते। अतः लोकदृष्ट्यापि यद्यपि बहुधा बहुषु स्थलेषु भाष्यकृता तथा प्रोक्तं वर्तते, यद्यपि सम्पूर्णमपि महाभाष्यं पस्पशाहनिकं यदा अस्माभिः अवलोक्यते तदा भाति यदालौकिकमेव एतस्य प्रयोजनं वैशिष्ट्यं वर्तते। किन्तु तथा न। भाषायां सा कापि भाषा भवितुमर्हति, कस्याञ्चिदपि भाषायां यदि सन्देहः भवति शुद्धं वाक्यम् अशुद्धं वा, तदा व्याकरणं विना निर्णयः कथमपि अस्माभिः कर्तुं न शक्यते। अतः यद्यपि इदं प्रयोजनं व्याकरणस्य इदं वैशिष्ट्यं भगवता पतञ्जलिना वेददृष्ट्या यज्ञदृष्ट्या प्रदत्तं, किन्तु मन्येऽहं लोकदृष्ट्या सर्वाधिकम् अस्य वाक्यस्य प्रयोजनं वर्तते। अग्रेपि यदि पश्यामः किमर्थम् अस्माकं व्याकरणं विशिष्टं वर्तते, तदा अन्येषु विभागेषु अन्येषु विषयेषु एवं नास्ति यद् व्याकरणं विना भौतिक शास्त्रं पठितुं न शक्यते, गणित शास्त्रं पठितुं न शक्यते, रसायन शास्त्रं पठितुं न शक्यते, एवं नास्ति। यः सम्यक् ग्रामर न जानाति, व्याकरणं न जानाति, किन्तु सम्यक् मैथ जानाति, फिजिक्स जानाति, एतावता अन्य विभाग संबद्धेषु विषयेषु तथा स्थितिर्न वर्तते। किन्तु इदं व्याकरणं तादृशं व्याकरणं वर्तते येन व्याकरणेन विना समग्रमपि संस्कृत वाङ्मयं पठितुमेव न शक्यते। पठितुम् इत्यस्य अभिप्रायः वर्तते आपाततः पठितुं शक्यते, किन्तु तस्य शास्त्रस्य यद् रहस्यं तद् रहस्यं व्याकरणं विना अवगन्तुं न शक्यते। नाहं ब्रवीमि तत्तत् शास्त्रकाराः तत्तद् विषय विशेषज्ञाः ऋषयः उक्तवन्तः। पश्यन्तु, कदाचित् भास्कराचार्यस्य ग्रन्थं वयं पश्यामः। भास्कराचार्यः किं वदति, तत्र एकत्र लिखति सः, भवति श्रवणेऽधिकारी। एकं वाक्यं, तस्य पद्यद्वयम् अस्माभिः दृष्टम्, एकत्र वर्तते, यतोहि महद् महद् पद्यं
अहम अत्र श्रावयामि भवतां कृते। पश्यतु, वादी व्याकरणं विनैव विदुषां धृष्टः प्रविष्टः सभां जल्पन जल्पन अल्पमतिः अस्मयात् पटु बटु भ्रूभंग वक्त्रोक्तिभिः ह्रीडः सन उपहासमेति गणको गोलानभिज्ञस्तथा। तर्हि अत्र तेन ज्योतिर्विदा व्याकरणस्य महती प्रशंसा कृता वर्तते। अन्यत्रापि एकत्र क्वचित् लिखितं, पश्यतु, यो वेद वेद वदनं सदनं हि सम्यक् ब्राह्म्यास वेदमपि वेद किमन्य शास्त्रम्। अग्रे लिखति, यस्मादतः प्रथमेवाधित्य धीमान् शास्त्रान्तरस्य भवति श्रवणेऽधिकारी। पश्यतु, इदानीम् आधुनिके विभागे कश्चन गणितं पठति, तस्य कृते व्याकरणस्य अनुबन्धः नास्ति। यद अनेन गणितज्ञेन अवश्यं व्याकरणं पठनीयं, किन्तु अस्माकं संप्रदाये तथा स्थितिर्न वर्तते। ज्योतिषशास्त्रं पठनीयं चेत् भवद्भिः अवश्यं व्याकरणं पठनीयं। तद् व्याकरणं किं व्याकरणं पठ्यते इत्यत्र इदानीम् अहं न गच्छामि, यतोहि संस्कृत भाषायाम् अनादिकालतः अविच्छिन्न प्रवाहेण नानाविधानि व्याकरणानि परंपरायां समुपलभ्यन्ते, पठ्यन्ते, इदानीमपि पाठ्यन्ते। न केवलं पाणिनीयं व्याकरणम्, अथापि इदानीं व्याकरणं नाम पाणिनीयमेव व्याकरणं सामान्यतः सर्वैः ज्ञायते। तर्हि ज्योतिषशास्त्र पठनाय अपि अस्माकं संप्रदाये व्याकरणम् आवश्यकम्, यतोहि तदपि शास्त्रं वाक्यमयं, तत्रापि वाक्यानि एव सन्ति, भाषा एव वर्तते, तत्रापि व्युत्पत्तिः, धातुः, प्रत्यय इत्यादि विज्ञानम् आवश्यकम्। एतावता व्याकरणस्य वैशिष्ट्यं न केवलं वेदार्थम्, अपितु वेदस्य यानि अङ्गानि अन्यानि सन्ति, याः तत्सम्बन्धिन्यः अस्मृतयः विद्याः, तासां सर्वासां कृते एषा व्याकरण विद्या आवश्यकी वर्तते। एवमेव एकस्मिन् दिने एकदा केनापि साहित्यिकेन एकत्र मां प्रति प्रोक्तं, साहित्यशास्त्रम् अस्माभिः व्याकरणं विनापि तर्कशास्त्रं विनापि पठितुं शक्यते। मया प्रोक्तं नैव संभवति, सामान्यतः भवता अवगन्तुं शक्यते, किन्तु साहित्यशास्त्रस्यापि वैशिष्ट्यं, रहस्यं, तत्र निगूढं रहस्यं ज्ञातुं व्याकरणम् आवश्यकं वर्तते। यथा इदानीं रसगंगाधरः, ध्वन्यालोकः, साहित्यदर्पणः, किं वा काव्यप्रकाशः, व्याकरणं विना कश्चन पठितुं न अर्हति। किन्तु शब्द व्युत्पत्ति प्रक्रिया यद्यपि अन्यस्मिन् व्याकरणेपि वर्तते, आंग्ल व्याकरणेपि वर्तते, किन्तु सा प्रक्रिया न्यूना, किंच तथा सुस्पष्टा सा प्रक्रिया नास्ति। किन्तु अस्माकं व्याकरणं तथा विधं व्याकरणं वर्तते, यस्य व्याकरणस्य इदं वैशिष्ट्यम्, एकमपि पदं किं धातोरपि व्युत्पत्तिः अत्र भवितुमर्हति। तर्हि एतावन्तः अस्यां भाषायां शब्दाः सन्ति, किन्तु कश्चनपि तेषु शब्दः व्याकरणाद् बहिः गन्तुं नार्हति। तत्र प्रत्येकं शब्दस्य व्युत्पत्तिः व्याकरणेन प्रतिपादयितुं शक्यते। एतावता अन्येषां व्याकरणानां तथा वैशिष्ट्यं नास्ति, यथा वैशिष्ट्यम् अस्माकं व्याकरणशास्त्रस्य। अतएव आनन्दवर्धनः ध्वन्यालोके वदति, मूलं तस्य वाक्यं यद् वर्तते पश्यन्तु, सः तत्र वदति, काव्यस्य आत्मा ध्वनिरिति बुधैर्यः समाम्नात् पूर्वः इति मूलं वाक्यं तस्य।
तेनैव आनन्दवर्धनेन पुनः तत्र वृत्तिर्लिखिता तस्यां वृत्तौ बुधैरिति पदस्य व्याख्यानम् एवं सह व्याचस्ते किं व्याख्यानं करोति प्रथमे वै विद्वांसः वैयाकरणाः व्याकरण मूलत्वात् सर्वविद्यानां। पश्यतु अत्र प्रथमे वै विद्वांसः वैयाकरणाः अनया उक्त्या तत्र वैयाकरण प्रशंसा द्वारा व्याकरणस्य प्रशंसा एवं शास्त्रे दृश्यते। क्वचित् शास्त्र प्रशंसा द्वारा शास्त्रज्ञस्य प्रशंसा, क्वचित् शास्त्रज्ञ प्रशंसा द्वारा तच्छास्त्रस्य प्रशंसा उभयथापि दृश्यते। अतः अत्र व्याकरणस्य सर्वविद्यामूलत्वम् अत्र आनन्दवर्धनेन वृत्तौ लिखितं वर्तते। एतावता साहित्यशास्त्रमपि व्याकरणं विना पठितुं न शक्यते। एतावता व्याकरणस्य वैशिष्ट्यं महत्त्वं न केवलं वैयाकरणानां कृते अपितु अन्येषां शास्त्रज्ञानां कृतेपि तथैव वर्तते। किंच इतोपि अस्य किं वैशिष्ट्यम्? अहं प्रयोजने न गच्छामि, प्रयोजनं तु भवद्भिः ज्ञायते एव। पश्यन्तु अन्ये शास्त्राणि द्विविधानि त्रिविधानि वा वक्तुं शक्यन्ते। एकस्य शास्त्रस्य केवलं लौकिकं प्रयोजनं भवति, अपरस्य शास्त्रस्य केवलम् अलौकिकं प्रयोजनं। कस्यचित् शास्त्रस्य दृष्टमपि प्रयोजनम् अदृष्टमपि प्रयोजनम्। अतएव स्मृतयः बहुरूपाश्च दृष्टादृष्ट प्रयोजनाः इति वचनं हरिणा प्रोक्तं वर्तते। तथैव अत्र व्याकरणस्य रूपत्रयं सामान्यतः अस्माभिः अवाप्यते। रूपत्रयं वक्तुं शक्यते, पक्षत्रयं वा। एकस्तावत् प्रक्रियापक्षः, अपरस्तावत् परिष्कारपक्षः, पुनः दार्शनिकपक्षः। अहं तु वदामि वस्तुतः अत्र पक्षद्वयमेव, प्रक्रियापक्षः दार्शनिकपक्षः। परिष्कारपक्षस्तावत् मध्यमणिन्यायेन उभयोः पक्षयोः पोषकः अयं पक्षः। यतो हि परिष्कारेण काचित् प्रक्रिया सिद्ध्यति, प्रक्रियायां सुस्पष्टता भवति। एवमेव दार्शनिकाः बहुविधाः विषयाः सन्ति, येषु विषयेषु सुस्पष्टता परिष्कारेण भवति। अतः परिष्कारः कश्चन अतिरिक्तः पक्षः नास्ति। अधिकतरं प्रक्रियायाः साधकं क्वचित् क्वचित् दर्शनस्यापि साधकः अयं परिष्कारपक्षः भवति। यदि व्याकरणस्य केवलं प्रक्रियापक्षः एव भवेत्, रूपसिद्धिरेव भवेत्, वाक्यरचना एव प्रयोजनं भवेत्, तदा अस्माभिः वक्तुं शक्यते अन्यद् व्याकरणम् अन्यस्यां भाषायां यद् व्याकरणं लिखितं तदवदिदम् अस्माकं व्याकरणं। किन्तु तथा न। अस्य व्याकरणस्य दार्शनिकमपि स्वरूपं वर्तते, तदपि अन्य दर्शनापेक्षया विशिष्टं सरलं च रूपम् अस्य दर्शनस्य। अतएव वदति इयं सा मोक्षमाणानाम् अजिह्मा राजपद्धतिः। यतो हि अस्माकं सिद्धान्तः न केवलम् अस्माकं सिद्धान्तः अपि श्रुतिरपि तथैव वदति। तत्र ब्रह्म साक्षात्कारात् मोक्षः जायते। तर्हि ब्रह्म नाम किमिति आयाति चेत् अस्माभिः सर्वैः शाब्दिकैः सर्वथा सर्वत्र उच्यते ब्रह्म तावत् शब्दतत्त्वमेव। शब्दतत्त्वादतिरिक्तं किंचित् ब्रह्म नास्ति इति अस्माकं सर्वेषां वैयाकरणानाम् उद्घोषः। तत्र किंचित् किंचित् वैमत्यं वर्तते। तस्य ब्रह्मणः तस्य शब्दतत्त्वस्य किं स्वरूपं हरिमते नागेशमते अन्येषां मते कश्चन विभेदः भवितुमर्हति, किन्तु इदम् अस्माभिः अङ्गीक्रियते। शब्दतत्त्वमेव ब्रह्मतत्त्वं यथा वाक्यपदीये आदौ प्रोक्तं वर्तते। तस्य शब्दतत्त्वस्य साक्षात्कारः यदि
व्याकरणेन भवति तर्हि मोक्षः अस्य प्रयोजनं केनापि अस्वीकर्तुं न शक्यते। एतावता यथा अन्येषां न्यायादि दर्शनानां स्वस्वपद्धत्या मोक्षः प्रयोजनं तथैव अस्माकं व्याकरण दर्शनस्यापि तत्प्रयोजनम् अस्ति। एतावता अन्यस्माद् व्याकरणाद् अस्य वैशिष्ट्यं महत्त्वं वर्तते। अतएव सामान्यतः भाष्यकारः आदौ वदति, किं वदति, व्याकरणस्य प्रयोजनं तेन प्रोक्तं यतो हि भगवता पाणिनिना व्याकरणं किमर्थं पठनीयम् इति क्वापि न प्रोक्तम्। व्याकरणस्य किं प्रयोजनं भगवान् पाणिनिः न वदति। तस्य कारणं नागेशेन आदौ एव प्रतिपादितम्। यतः श्रुतिरियं वदति ब्राह्मणेन निष्कारणो धर्मः षडंगो वेदो अध्ययो ज्ञेयश्च। अनेन वचनेन अनया श्रुत्युक्तया अस्य व्याकरणाध्ययनस्य नित्यकर्मता प्रतीयते। तर्हि यथा लोके नित्यस्य संध्या वंदनादि कर्मणः अंतःकरणशुद्ध्यतिरिक्तं किंचित् फलम् अस्माभिः न पृच्छते, तथैव यदि इदं व्याकरणाध्ययनम् अस्माकं नित्यं कर्म तदा नित्यस्य कर्मणः फलाकांक्षा न भवति। उत्तमाधिकारिणां प्रवृत्तिर्जायते एव। एतावता अस्य उद्देश्यम् अस्य प्रयोजनम् अष्टाध्याय्यां भगवान् पाणिनिः नैव ब्रवीति, किन्तु वार्तिकृता अत्र धर्म नियमः इत्यादि पदेन धर्मः स्वर्गः प्रयोजनं प्रोक्तम्। किन्तु उभाभ्यां प्रयोजनाभ्यां लौकिकानां प्रवृत्तिर्न संभवति। किंच यस्य पुरुषस्य बौद्धादेः स्वर्गे नरके विश्वासः एव नास्ति तस्य व्याकरणे प्रवृत्तिर्न स्यात्। किन्तु तस्य कृतेपि व्याकरणम् आवश्यकम्। अतः तादृशं किंचित् वैशिष्ट्यं महत्त्वं भाष्यकृता प्रतिपादनीयम् इति कृत्वा आदौ अथ शब्दानुशासनम् इति वचनेन साधु शब्द ज्ञानं सामान्य भाषायां वक्तुं शक्यते। साधु भाषा ज्ञानं साधु वाक्य रचनायाः कृते इदं व्याकरणाध्ययनम् अस्य व्याकरणस्य आवश्यकता वर्तते इति भगवान् भाष्यकारः अत्र आदौ प्रतिपादयति। अतएव कैयटस्य इदं वचनं वर्तते भाष्यकारः विवरणकारत्वात् व्याकरणस्य साक्षात् प्रयोजनम् आह अथ शब्दानुशासनमिति। तर्हि अग्रे यानि प्रयोजनानि भाष्ये प्रतिपादितानि तानि व्याकरणस्य प्रयोजनानि न, अपितु व्याकरण ज्ञानात् साधु शब्द ज्ञानम् इदं फलं लभ्यते। तस्य फलस्य किं फलं? तदा रक्षादि फलम्। अतएव रक्षादीनि व्याकरणस्य परंपरया प्रयोजनानि इति तत्रैव प्रतिपादितं विदितचरं तत्र भवता। अग्रे यदा प्रयोजनं प्रतिपादयति तदा एकं वाक्यम् आगतं रक्षार्थं वेदानाम् अध्ययनं व्याकरणम्। अनेन वेदाध्ययनं प्रयोजनमिति न, स्वयमेव तत्र कैयटः वदति रक्षार्थं वेदानाम् अध्ययनं व्याकरणम् इत्युक्त्या इति वचनेन भाष्यकारः अस्य पुरुषार्थ साधनताम् आह। अस्य नाम व्याकरणस्य पुरुषार्थ साधनत्वं वक्ति, किंतु अनेन सुस्पष्टता न जाता। अतएव नागेशः अग्रे प्रतिपादयति व्याकरणं यदा पठ्यते तदा सम्यक् वेदाध्ययनं। सम्यक् वेदाध्ययनं नाम अर्थ ज्ञान पुरस्सरं वेदाध्ययनं। यदा सम्यक् वेदार्थ ज्ञानं तदा अनुष्ठान स्वरूप परिचयः, यज्ञ स्वरूप परिचयः। यदा अनुष्ठान परिचयः तदा तेन अनुष्ठानेन धर्मः उत्पद्यते, तेन धर्मेण मोक्षः अवाप्यते। अतः अंततः
अस्य व्याकरणस्य अनया पंक्त्या अनेन वचनेन भगवान भाष्यकारः मोक्षं प्रयोजनं वक्ति। यद्यपि अग्रे यदा गौण प्रयोजनानि तेन प्रतिपादितानि तेषु गौण प्रयोजनेषु महता देवेन न साम्यं यथा स्यात् तितौ पुनन्ति सक्तुमिव इत्यादिषु स्थलेषु यद्यपि मोक्ष रूपं प्रयोजनं भगवता भाष्यकृता प्रतिपादितमेव, किन्तु अनया पंक्त्यापि तदेव प्रयोजनं प्रतिपादितम्। अन्ते इदं वक्तव्यं यत् अन्येषां व्याकरणानां तत्र केवलं शब्द साधुत्वमपि यादृशम् अस्माकं साधुत्वं तादृशं साधुत्वम् अन्यासु भाषासु नैव अङ्गीक्रियते। अस्माकं साधुत्वमपि अलौकिकं पुण्यजनकतावच्छेदक धर्म विशेषः तादृशं पुण्यं पापं वा इति कंसेप्ट सिद्धान्तः अन्यासु भाषासु व्याकरण द्वारा नास्त्येव। केवलम् अत्रैव व्याकरणे तादृशः सिद्धान्तः तादृशं मतं वर्तते। एतावतापि अस्य व्याकरण शास्त्रस्य वैशिष्ट्यं महत्त्वम् अस्माभिः अङ्गीकार्यम्। इदानीं यद्यपि बहुधा अस्य व्याकरणस्य प्रशंसा वर्तते, प्रायेण तानि प्रशंसावचनानि अर्थवादवचनानि भवन्ति। सर्वैरपि शास्त्रज्ञैः स्वस्वशास्त्रस्य प्रशंसा कृता वर्तते। यदा वयं ज्योतिषशास्त्रं पठामः तदा तदेव शास्त्रं मुख्यं, यदा साहित्यशास्त्रं पठामः तदा तदेव शास्त्रं मुख्यं। किमर्थम् इदम् अस्माभिः अवगम्यते, इदम् उच्यते? कारणम् इदं वर्तते। पश्यन्तु, अस्माकं सर्वाणि शास्त्राणि परस्परं सम्बद्धानि सन्ति। यदि सम्यक् वेदार्थावगमः इष्यते चेत् न्यूनातिन्यूनम् अस्माभिः सर्वेषां शास्त्राणां प्रकरणग्रन्थाः अवश्यं पठनीयाः। न चेत् अधिकं तर्हि न्यायशास्त्रं मीमांसाशास्त्रं शास्त्रद्वयस्य संस्कारः व्याकरण ज्ञानं चेत् अन्यत् शास्त्रं पठनीयं, नो चेत् अन्यस्य शास्त्रस्य पठनेन तादृशः लाभः भवितुं नार्हति यादृशः लाभः अस्माभिः अपेक्षते। अतः तर्क दृष्टिः व्याकरण साधनं यदि भवति अस्माभिः किमपि पठितुं शक्यते। अतएव किं भवति, प्रायेण वैयाकरणाः सर्वदा वदन्ति व्याकरणमपि पठनीयं चेत् न्यायशास्त्रम् अवश्यं पठनीयम्। यदि तर्क बुद्धि नास्ति, न्यायशास्त्रस्य भाषा ज्ञानं नास्ति, वाद भाषायाः विज्ञानं नास्ति, तर्हि क्वचित् क्वचित् भाषायां विदुषामपि स्खलनं जायते एव। इदम् अस्माभिः दृश्यते। यस्य तल प्रत्ययः कुत्र भवति, त्व प्रत्ययः कुत्र भवति, तेन कः अर्थः समायाति इति ज्ञानं नास्ति चेत्, अन्यथा बहुत्र विद्वद्भिः सौन्दर्यता एवं विधाः शब्दाः तत्र तत्र प्रयुज्यन्ते, तत्र अर्थाशुद्धिः। किन्तु इमाम् अशुद्धिं स एव सम्यक् जानीयात् यस्य वाद भाषायापि अभ्यासः वर्तते। एतावता व्याकरणस्य ज्ञानं न्याय दृष्टिः तर्क दृष्टिः। यद्यपि तर्कस्य प्रत्याख्यानं तत्र तत्र कृतं वर्तते, किन्तु तर्कस्य प्रत्याख्यानं नास्ति वाक्यपदीये। वेद विरुद्धाः वेद प्रतिकूलाः ये तर्काः सन्ति ते तर्काः खण्डिताः सन्ति। अतः तर्कशास्त्रं व्याकरणशास्त्रम् एतत् शास्त्रद्वयम् अधीत्य अस्माभिः अन्यत् शास्त्रं पठनीयम्। अन्यदपि इदानीं यद्यपि व्याकरणस्य महत्त्वं वैशिष्ट्यं मयापि किञ्चित् किञ्चिदेव दृष्टं, समयाभावात् किमपि वक्तव्यं चेत् अवश्यं किञ्चित् द्रष्टव्यं भवति। किम् इदानीं व्याकरणेपि बहुविधानि व्याकरणानि सन्ति इति भवद्भिः सर्वैः तानि व्याकरणानि ज्ञायन्ते, तेषां नामानि अस्माभिः सर्वैः श्रुतानि एव।
तेषु व्याकरणेषु अपि यदिदं पाणिनीयं व्याकरणं तद अद्भुतं सर्वसामान्यग्राह्यं सर्वशास्त्रोपकारकम्। तस्य कारणं किमस्ति पश्यतु। परंपरायां द्विविधं व्याकरणम् अस्माभिः दृश्यते। तत्र किंचित् व्याकरणं लोकभाषा संबद्धमेव भवति, वेदभाषा संबद्धं तद् व्याकरणं नास्ति, यथा कात्यायनादि व्याकरणं। किन्तु किंचित् व्याकरणम् एवं वर्तते प्रातिसाख्यादिकं, यस्य व्याकरणस्य संबंधः केवलं वेदैः साकं वर्तते, लोकभाषया साकं संबंधः नास्ति। किन्तु इदं पाणिनीयं व्याकरणं तादृशं व्याकरणं वर्तते येन व्याकरणेन वेदभाषायाः अपि शुद्धिः, लोकभाषायाः अपि शुद्धिः। अतएव अस्य व्याकरणस्य अधिकं किंचित् वैशिष्ट्यं महत्त्वं वर्तते। यद्यपि इदं नाहं ब्रवीमि, इतः प्राग यावन्ति व्याकरणानि सन्ति तेषां सर्वेषां व्याकरणानां लोक वेदाभ्यां संबंधः नास्ति। तत्र अन्यदपि व्याकरणम् आपिशलादिकं व्याकरणमस्ति, यस्य संबंधः वेदेन साकं लोकभाषया साकं वर्तते, किन्तु समग्रता संपूर्णता तत्र नास्ति। गौरवं तदा भवति यदा पूर्णता भवति। यथा इदानीम् अस्माकं मुख्यातिथे अत्र राजन्ते, तेषां विश्वविद्यालयस्य ध्येयवाक्यमिदं पूर्णता गौरवाय। तर्हि पाणिनीय व्याकरणे एव पूर्णता वर्तते, भाषायाः, लोकभाषायाः, वेदभाषायाः। यद्यपि भाषायाः अपि त्रैविध्यम् अस्माभिः द्रष्टुं शक्यते, संस्कृतेपि। इदं तावत् रामायणाद् अस्माभिः अवगम्यते। रामायणे यदा सुन्दरकाण्डे हनुमतः विषये इदं वाक्यम् आगतं, बहु सम्यक् निरूपणं कृतम् आचार्यैः, पूज्यपादैः, ब्रह्मलीनैः, पंडित रामप्रसाद त्रिपाठी वर्यैः। स्वकीये प्रमाण प्रमेय ग्रंथः कश्चन तेषां वर्तते, पाणिनीय व्याकरणे प्रमाण समीक्षा इत्यत्र तस्य समीक्षणमपि सम्यक् कृतम्। यानि यानि व्याकरणानि सन्ति तेषां व्याकरणानां किं स्वरूपं, कस्य व्याकरणस्य केवलं वैदिक भाषया साकं संबंधः, कस्य व्याकरणस्य केवलं लोकभाषया साकं संबंधः, तत्र किं किं व्याकरणं वर्तते, पाणिनी व्याकरणमिव यस्य संबंधः उभयत्रापि अस्ति इति बहु सम्यक् सूक्ष्म दृष्ट्या सरल भाषया तेषां लेखनी तु अद्भुता। कश्चन अपि पठति सम्यक् अवगच्छति सहजतया, यथा सर्वत्र एकं पदम् आगच्छति अनायासेन। अनायासेन इत्यस्य एवं नास्ति, प्रयासं विनैव। अतएव नैयायिकैः अस्य लक्षणा क्रियते, तत्र अल्पायासेन इत्यर्थः। तर्हि अल्पायासेनैव समग्रमपि विषयम् अवगन्तुम् अहं शक्नोमि। तथाविधः तेषां ग्रन्थः यत्र कुत्रापि तैः लिखितं तादृशमेव लिखितं, सामान्य भाषया, सहज भाषया। तत्रैव मया दृष्टं किं किं व्याकरणं कथं कथं। पूर्वमेवम् आसीत् यत् पाणिनीयमेव व्याकरणं तथा वर्तते, किन्तु एवं न, अन्यदपि व्याकरणमस्ति, किन्तु तत्र पूर्णता नास्ति। अतएव पूर्णतायाः अभावकारणेन गौरवं नास्ति। पाणिनीय व्याकरणे तु गौरवं वर्तते। भाषायाः यत् त्रैविध्यं, त्रैविध्यं कथम् उच्यते, रामायण दर्शनेन एवं भाति। तत्र हनुमान् वदति, एकं वाक्यमस्ति, यदि वाचं प्रदास्यामि द्विजातिरिव संस्कृतां रावणं मन्यमाना मां सीता भीता भविष्यति, वाचं चोदाहरिष्यामि मानुषीमिह संस्कृतां। तर्हि एका वेद भाषा, अलौकिकी भाषा, अपौरुषेयी भाषा, परमेश्वर वाणी इति वक्तुं शक्यते। किन्तु या लौकिकी भाषा सापि द्विविधा, द्विजाति विषयभूता, इतर मानव प्रयोग विषया भाषा। सा यो भाषा मानुषी भाषा इति पदेन प्रायेण सुन्दरकाण्डे प्रोक्तं वर्तते, भवेन्न। किन्तु पाणिनीयमेव व्याकरणं तादृशं व्याकरणं यस्य व्याकरणस्य समग्रतया
लौकिक वैदिक शब्दाभ्याम संबंधः वर्तते। एतावता अस्य अन्य व्याकरणापेक्षा इदानीम् अन्यद् व्याकरणं नाम संस्कृत व्याकरणं यत्तावत् ऐन्द्रं चन्द्रम् इत्यादिकं व्याकरणं लोके प्रसिद्धं तस्माद् अस्य वैशिष्ट्यम् अतिशेते वर्तते पाणिनीय व्याकरणस्य। अन्यदपि पश्यतु, यदा किंचिदेव आंग्ल भाषा अस्माभिः अधीता, बहु ज्ञानं नास्ति, इदम् अस्माकं पाणिनीय व्याकरणं कथं करणीयम् इत्यत्र चर्चां विधाय भाष्यकृता प्रोक्तं वर्तते। उत्सर्गापवादाभ्याम किंचित उत्सर्ग शास्त्रं कर्तव्यं, किंचित अपवाद शास्त्रं कर्तव्यं। तत्र लक्षणे अहं नागच्छामि, भवद्भिः ज्ञायते। तर्हि उत्सर्गापवादाभ्याम इदं व्याकरणं रचितम्। अन्यदपि अस्य व्याकरणस्य वैशिष्ट्यं पश्यन्तु। अन्यासु भाषासु यद्यपि उत्सर्गः अपवादः भवति, किन्तु उदाहरणं तत्रैव दीयते। उदाहरणं विना तस्य व्याकरणस्य पूर्णता नास्ति। किन्तु पश्यन्तु भो, एतावद् महद् व्याकरणमिदं, किन्तु शब्दज्ञानाय प्रतिपदं शब्दाः पाणिनिना कात्यायनेन भाष्यकारेण वा नैव प्रोक्ताः। केवलं लक्षणानि प्रोक्तानि, सूत्राणि प्रोक्तानि, क्वचित् क्वचित् निपातनेन अन्येन प्रकारेण वा साक्षात् लक्ष्याणि अपि प्रोक्तानि सन्ति, किन्तु तानि लक्ष्याणि न्यूनानि सन्ति। लक्षणानि एव प्रोक्तानि पाणिनिना। तैः लक्षणैः अनन्तानां शब्दानां ज्ञानं कर्तुं शक्यते। यथा सूर्यं परितः इयं पृथिवी भ्रमति, तथैव अस्माकम् अनंत शब्दराशिः पाणिनीयं व्याकरणं परितः बं भ्रमीति, संशयः नास्ति। तादृशम् इदं लक्षणं, यल्लक्षणं ज्ञात्वा यथा कश्चन अन्धः वर्तते, भीति साहाय्येन क्वापि गन्तुमर्हति, तस्य स्थलं न भवति, तदवदेव पाणिनीय व्याकरणं भीतिरिव वर्तते। तत्साहाय्येन यदि वयं गच्छामः, क्वचिदपि भाषायां स्खलं न भवति, क्वचिदपि वाक्यप्रयोगः, पदानि तत्र पाणिनिना न प्रोक्तानि, सूत्राणि प्रोक्तानि। एतावता अस्य व्याकरणस्य वैशिष्ट्यं वर्तते। अन्येषु व्याकरणेषु उत्सर्गः अपवादः पठ्यते, किन्तु अपवादः अस्ति, पुनः अपवादः, पुनः अपवादः, पुनः अपवादः। इदम् इत्थं किमपि अस्माभिः वक्तुं न शक्यते। किंच यदा नूतनाः प्रयोगाः तत्र समायान्ति, तदा तैः नूतनाः नियमाः करणीयाः भवन्ति। अत्र भो तथा स्थितिर्नास्ति। भगवान् पाणिनिः तथा विधमिदं व्याकरणं रचयामास, यस्मिन् व्याकरणे प्राचीनत्वमपि अस्ति, नूतनत्वमपि अस्ति। यदा यदा किमपि वस्तु निर्मीयते, तस्य वस्तुनः नाम किं भवति, उणादि सूत्रं पश्यामः, उणादयो बहुलं पश्यामः। तत्र धातुर्विज्ञानं, प्रत्ययविज्ञानं, प्रकृति प्रत्यय विज्ञानं यदत्र वर्तते, तेन विज्ञानेन भाषा सर्वदा पुष्टा भवति। तादृशमिदं व्याकरणम्, अतएव अस्य वैशिष्ट्यं वर्तते। अन्येषु व्याकरणेषु तथा स्थितिर्नास्ति। अतएव पश्यतु, भारतेन्दुकाले यादृशी हिंदी भाषा अस्ति, भारतेन्दु महोदयः इदानीम् आगच्छति चेत् आश्चर्यम् मनुते। तस्यां हिंदी भाषायां तादृशानि परिवर्तनानि आगतानि सन्ति, येषां परिवर्तनानां वर्णनम् अपि कर्तुं न शक्यते। सा हिंदी भाषा भिन्ना। इदानीन्तनी या हिंदी भाषा, सा सर्वथा भिन्ना जाता। किंचित् किंचिदेव साम्यम् इदानीं वर्तते। किंतु यदि आदिपुरुषः अपि इदानीम् आगच्छति, तस्य समीपे वयं संस्कृतं वदामः, तादृशमेव संस्कृतं। तस्य कारणं किम्? इदं व्याकरणं। तत् न केवलं पाणिनीयं व्याकरणं, वस्तुतः पाणिनीयं व्याकरणम् अनादि व्याकरणम्। अतएव इदं व्याकरणं वाक्यपदीयकारेण अस्मृतिरिति पदेन प्रोक्तं। सैषा व्याकरण स्मृतिः। ते नियमाः सर्वदा भवन्ति। तेषां नियमानां तत्तत्काले ते ऋषयः स्मरणं कृत्वा
तान् नियमान् संस्मृत्य ते पुनः व्याकरणं रचयन्ति। एतावता पाणिनिना स्मृतमिदं व्याकरणं तावदेव। अतः सर्वेषां संस्कृत व्याकरणानां तत्र महत्त्वं वैशिष्ट्यं वर्तते एव। किंच अग्रे यदा वयं गच्छामः, पश्यतु इदानीं हिंदी भाषायाम् आंग्ल भाषायां यद् व्याकरणं लिख्यते तत्र वार्तिकं न भवति, पुनः भाष्यं न भवति, भाष्यस्य पुनः टीका प्रटीका न भवन्ति। अत्र भो तादृशं नास्ति। भगवता पाणिनिना माहेश्वरं सूत्रं समधिकृत्य एकं वैज्ञानिकं अष्टाध्यायी नामधेयं व्याकरणं रचितं। किंतु तदेव व्याकरणम् अधिकृत्य पुनः कात्यायनेन वार्तिकं लिखितम्। अनन्तरं भाष्यकारेण पतंजलिना महाभाष्यं तत्र रचितम्। एवञ्च मुनित्रयमिदं व्याकरणं, मुनित्रय प्रणीतमिदं व्याकरणं पुनः तत्र कस्य महत्त्वं, कुत्र महत्त्वं, कथं महत्त्वम् एतदपि अस्माभिः तत्र अग्रे परिभाषितं। यथोत्तरं मुनीनां प्रामाण्यम् इत्यादि वचनैः पुनः एका व्यवस्था अस्माभिः दत्ता। इदानीं यदहं वदामि अस्य व्याकरणस्य वैशिष्ट्यं, यतोहि यदा व्याकरणम् इति वदामः तदा न केवलम् अष्टाध्यायी, अपि तु अष्टाध्यायी ग्रन्थादारभ्य इदानीं पर्यन्तं यावन्तः अपि व्याख्या ग्रन्थाः अस्माकम् आचार्यैः प्रणीताः ते सर्वेपि ग्रन्थाः व्याकरणस्य वैशिष्ट्यं महत्त्वं प्रतिपादयन्ति। पश्यतु, क्वापि लोके ईदृशं व्याकरणं न भवति यद् व्याकरणं धर्मशास्त्रस्य व्यवस्थां करोति, समाजस्य व्यवस्थां करोति, स्त्रीणां व्यवस्थां करोति, गुरु शिष्योर व्यवस्थां करोति, ब्राह्मणस्य परिभाषां ददाति, शूद्रस्य परिभाषां ददाति। तादृशं व्याकरणं केवलं पाणिनीयं व्याकरणं। पाणिनीय व्याकरणे तु संकेत रूपेण विषयः वर्तते। तस्य संकेतितस्य विषयस्य स्फोटनं महाभाष्ये दृश्यते। साधुत्व प्रक्रिया, दर्शन प्रक्रिया अस्माभिः ज्ञायते एव, किंतु तत्र समाजस्य कथं व्यवस्था, शासनस्य कथं व्यवस्था, व्यवहारस्य कथं व्यवस्था, स्त्रीणां पुरुषाणां, ब्राह्मणस्य कः धर्मः, तत्र भक्षाभक्ष्य विषये, गम्यागम्य विषये, सर्वेषु विषयेषु परिचर्चा अस्मिन् व्याकरणे वर्तते। अतएव अस्य व्याकरणस्य वैशिष्ट्यं महत्त्वम्। एकत्र वयं तादृशाः बहवः विषयाः अस्माभिः चिताः सन्ति, किन्तु सर्वत्र अहं न गच्छामि। केवलम् एकं यदा कौमुदीं पठामः, चतुर्वाद किञ्चिदेव अहं वदामि, अग्रे पुनः अस्माकं व्याख्यानम् अस्ति। कौमुदीं यदा पठामि तदा लिखितं गुरोर्दोषावरणं छत्रं तच्छीलः अस्य इति छात्रः। किन्तु भाष्यकारः तथा व्याख्यानं न करोति, अत्यन्तं सुन्दरं सरलं च व्याख्यानं करोति। तत्र किं वदति सः, छत्रम् अस्य इति छात्रः। यद्यपि तत्र बहवः विषयाः सन्ति, संक्षेपेण वदामि। यस्य छत्रम् अस्ति सः छात्रः। तदा वदति भो राजपुरोहितः अपि छात्रः स्यात्, तस्य पार्श्वेपि छत्रम् अस्ति। तदा वदति न, छत्रं तावत् गुरुः, गुरुः छत्रमिव यस्य वर्तते स छात्रः। तर्हि छत्रस्य किं कार्यं भवति? तत्र भाष्यकारः वदति वर्षातपाभ्यां छत्रम् अस्मान् रक्षति, तथैव गुरुरपि शिष्यं रक्षति। अतः गुरोः दायित्वमिदं यत् शिष्यः छात्रः रक्षणीयः तेन, किन्तु शिष्यस्यापि दायित्वं तत्र उक्तं भाष्यकृता। भाष्यकारः वदति किं जीर्णं शीर्णं छत्रम् अस्मान् रक्षति, रक्षितमेव छत्रम् अस्मान् रक्षति। अतः गुरु शुश्रूषादिना तत्र गुरुः रक्षणीयः, रक्षितः गुरुः छत्रमिव शिष्यं रक्षति। एतावता गुरोर् शिष्ययोः कीदृशः सम्बन्धः इति सम्बन्धः महाभाष्ये व्याकरणे प्रतिपादितः वर्तते। ब्राह्मणः कथं भवति, कर्मणा जन्मना इत्यादिना ब्राह्मणस्यापि परिभाषा तत्र तत्र भाष्यकारः ददाति।
तत्र बहवः विषयाः एवं सन्ति, केवलं समाजस्य जावन्तः अपि विषयाः भवितुमर्हन्ति, ये व्यवहाराः भवन्ति तत्र प्रायेण तत्र किमपि कश्चनपि व्याजः भवेत्, तेन व्याजेन भगवान् भाष्यकारः प्रतिपादयति। यतः अस्माभिः 4 पुनः एकं व्याख्यानमस्ति, किञ्चित् अन्यदपि वक्तव्यमासीत्, किन्तु भवद्भिः अहम् अत्र आहूतः, यद्यपि अस्माकं ज्ञानं नास्ति, किमपि दृष्ट्वा अस्माभिः उक्तं वर्तते। अथा विशिष्य तत्र निदेशकाः अस्माकं पूज्याः, अस्माकं समेषां पूजास्थानानि अत्र त्रिपाठिवर्याः सन्ति, तेषामहं कार्तज्ञं प्रकटयामि यत् तैः अस्माकं कृते ईदृशः पुण्यकरः समयः दत्तः। अथ च अत्र सन्ति मुख्यातिथयः अस्माकं पूज्याः गोपबन्धुमिश्र महोदयाः, तेषां चरणयुगले अनन्तान् प्रणामान् विनिवेद्य भवतां समेषां मङ्गलं कामयमानः भगवन्तं श्री विश्वनाथं संस्मरन् अत्रैव विरमामि।